शुभाभ्यां शुभैर्मुहूर्ते ब्राह्मणदिते प्रार्थयस्य भूतौ करे रामक्षेत्रे अस्मिन् वर्तमाने हरिचान्द्रमायण श्री क्रोधिनाम संवत्सरे उत्तरायणे हेमन्तऋतौ पुष्यमासे कृष्णपक्षे चौथ्यां तिथौ भृगुवासरे शुभस्य शुभनक्षत्रे शुभयोगे शुभकरणे विशिष्टायां शुभयुक्तो यजमा कविता चिरञ्जीवी। फल पुरुषार्थ सिद्ध्यर्थं मम कुमारस्य अन्न पाषाण पूजनं च करिष्ये। श्री महाभारती परमेश्वरस्य हनुमान् देवताभ्यं कुलदेवतत्पोचं मदेवताभ्यं कृते अन्नप्राशन।